अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्काण्डेयऋषिः अनुष्टुप्छन्दः। श्रीमृत्युञ्जयो देवता गौरीशक्तिः मम सर्वारिष्टं समस्तमृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं च जपे विनियोगः ध्यानं चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षसूत्रविलसत्पाणं हिमांशुप्रभं कोटीन्दुप्रगलत्सुधा प्लुततनुं हाराहिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत् रुद्रं पशुपतिं स्थाणुं नीलकण्ठम् उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कालकण्ठं कालमूर्तिं कालाग्निं कालनाशिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति भस्मोद्धूलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तं व्ययं शान्तं क्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वतीप्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धाङ्कितशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गङ्गाधरं शशिधरं शङ्करं शूरपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहिनीं मे नित्यं यावदायरोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति।